नमस्ते प्रिय प्रेक्षक अत्र श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः ज्ञानकर्मसन्न्यासयोगमिति चतुर्थ अध्यायात् समुद्धृतः 11तमः श्लोकः अहमत्र पठामि। ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहं मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। अथ श्लोकस्य पदच्छेदः। ये यथा मां प्रपद्यन्ते तां तथा एव भजामि अहं मम वर्त्म अनुवर्तन्ते मनुष्याः पार्थ सर्वशः। अनन्तरं श्लोकस्य अन्वयः। हे पार्थ, ये यथा मां प्रपद्यन्ते तान् तथा एव अहं भजामि। अन्ते श्लोकस्य सारांशश्च। भगवद् उपासना अस्य फलं च श्लोकादस्मात् भगवान् कृष्णः अर्जुनं प्रति विशदीकरोति। भो अर्जुन, निर्गुणाः निराकाराः सगुणाः सकाराश्च भूत्वा येन प्रकारेण जनाः भक्ताः माम् आश्रयन्ते तेनैव प्रकारेण अहं तान् अनुगृह्णामि च। धन्यवादः।